ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलंगं परशुमृगराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तुतिर्मुर्गणे व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ॐ श्री सांब सदाशिवाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो मम अहमजानि गर्वधमा त्वमजासि गर्वधम्मा गायत्री तिष्ठुं जगत्यनुष्ठुभङ्ग्या सह बृहतुष्ण्या ककुप्सूचिभिः सम्यन्तु द्वा द्विवदाचाश्चतुर्वदा त्रिवदाचाश्च खड्वदाः विछन्दाचाश्च सछन्दाः सूचिभिः सम्यन्तु द्वा सह सोमाः सह छन्दसयावृतः सह प्रमारिकयः सप्तदेव्याः पूर्वे काम्बन्तामनुदश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन्न जजाग्रतो दूरमुदयति देवं तदु सुप्ततथैवेति दूरं गमं ज्योतिगाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यवसो मनीक्षिणो यज्ञे गृणवन्तः गुधीराः जदपूर्वं यक्षमन्तः व्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जद्व्रत्यानमुदचेतो दधिश्च ज्योतिरन्तरमृतं व्रजासु यस्मान् हरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यद्परिगृहीतममृतेन सर्वं जेन जग्नस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् निजः सामजो मुखि यस्मिन् प्रतिष्ठिता रत्नाभाविवाराः यस्मिन् चितगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्त्वा निवयन्मनुख्याने नीयते सुविर्वार्जिन इव हि प्रतिष्ठं जदजि रञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीरखा पुरुषः सहस्राक्षः सहस्रपादः स भूमिगुं सर्वदा स्मृत्वादधिष्ठितसाङ्कुलं पुरुष एवेदगुं सर्वं जद्भूतं च भाव्यं उदामृतदस्वैशानो जदन्नेनातिरोहति एतावानस्य महिमा तो जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध उदयत्पुरुषः पादो सेहा भवत् पुनः ततो विक्वं व्यक्रामशासनानसने अभि ततो विराट जायत विराजो अधिपूरुषः सजातो अतरिचत पश्चात् भूमिमतो पुरः तस्माद्ज्ञा सर्वभूतः संवृतं बृहद्राज्यं वसुस्ताश्चक्रे वायव्यानारण्याग्राम्या च जे तस्माद्ज्ञा सर्वभूतारिचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् जदु तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादता गावो हजग्निरे तस्मात् तस्माज्जाता अजावयः तं यज्ञं वरहि किं प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिगयच्च चेदपुरुषं व्यदधुः कतिधा व्यकल्पयन्नामुखं किमस्यासीत् किं बाहु किमूरो बाधा उच्येते ब्राह्मणोऽशमुखमासीद्बाहुराजन्यः कृतः ऊरु तदश्च जद्वैस्यः वद्भ्यागुंसोत्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोद्यौः समवर्तत वद्भ्यां भूमिर्तिसः श्रोत्रा तथा लोकान् अकल्पयन् जपुरुषेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाजङ्ग्रेक्मैक्मा शरद्रविः सप्तास्यासन् वरिधयस्त्री सप्तसमिधः कृताः देवा यजन्तन्वान अवधन् पुरुषं वसुं जग्नेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्द्र यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिवीरसा च विश्वकर्मणः
समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मृतस्य देवत्वमा जानमग्रे वेदाहमेदं मुरुगं महन्तमादित्यवर्णं तमसः परस्तात् त्वमेव विदित्वातिमित्युमेति नान्यः पन्था विद्यते यनाय प्रजापति चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिवशन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वाज्यो देवेभ्यात्पति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रेष्ठते लक्ष्मी च वत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यातं मा इष्णन्निघाणम् ॐ मयि घाण सर्वलोकं मयि घाण हरिः ॐ आसुः सिसानो वृषभो न भीमो घना घना सोवणचरिगणीनां संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयसाकमिन्द्रः संक्रन्दनेना निमिषेण जिष्णुना जुकारेण दुश्चवनेन दिष्णुना तदिन्द्रेण जजय ततः सहंजुधो नर इकुहस्तेन विष्णा स इकुहस्तेः शनिसंगर्विवसे सगुंसश्चासयद्व इंद्रो गणेना सगुंसिष्ठोमपाबाहुर्दिव्रधन्वा प्रतिहिता वीरस्ता बृहस्पते परिधीयान् रथेन रक्षोहा मित्रान् अपवादमानः प्रभञ्जन् सेनाः प्रमणो जुधा जयन्नस्माकमेदविता रथानां बलविज्ञाय स्तवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्दरथमातिष्ठ गोवित गोत्रविदं गोविदं वज्रबाहुञ्जयन्तम् अन्मपिरमणन्तमोजसा इमगुं सजाता अनुवीर्यध्वमिन्द्रगुं सगायो अनुसवगुं रभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः सतमन्युरिन्द्रः दुश्चवनः व्रतनाखाडित्योऽस्माकगुं सेना अवतु प्रियोत्सो इंद्र आसानेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेनानामभिवञ्जतीना जयन्तीनां मरुतो यन्द्वग्रम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं सतरौग्रम् महामनसा भुवनच्यवानां घोखो देवानां जयतामुदस्तात् उदरखयमघवन्नाजुधान्युत्सतना मामकानामनागुं उदहत्वाजिनां वाजिनान्युदधानां जयन्ता जन्तु घोखा अस्माकमिन्द्र समित्रे खुदजे खस्माकं जा इखवस्ता जयन्तो अस्माकं वीरा उतरे भवन्तु तस्मा उदेवा अवताहवेको अमीकाञ्चितं प्रतिलोभयन्ति ग्रहाणां वानपे परेः अभिप्रेः निर्धारितु शोकैरन्धेना मित्रस्तमसा सचन्तामा अवशिष्टा परावद सरभ्ये ब्रह्मसगुंसिते गच्छामित्रान् भवतु स्वमामीकां कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः सर्मजचदो उग्रावः सन्दुवाहवो नादृक्षा यथा सदा असोयासेना मरुतः परेखामभेति न ओजसा स्प्रदमाना ताङ्गोहत तमसा पव्रतेन जथामि अन्यो अन्यन्न जानन्न चक्रबाणः संवदन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः सर्मजच्छतो विश्वाः सर्मजच्छतो मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तो हरिः ॐ विराट् बृहत्पिबतु सौम्यं मद्वायुदधनपदावविहृतं वातजूतो जो अवर्षद्त्वनां प्रजाः पुवोकपुरुधा विराजते उदुत्यञ्जातवेदसन्देव वहन्ति केतवः दृशे विश्वाय सूर्यं येनापावकचक्षसा भुरन्यन्तं जना अनु त्वं वरुणवशसि देव्या वर्धजो आगतगुं रथेन सूर्यत्वचा
मध्याजन्यगुं समञ्जाते तं प्रत्नधायं वै नश्चित्रं देवानां तं प्रत्नधा पूर्वधा विश्वथे मथा ज्येष्ठतातिं वरहि गतगुं सर्विदं प्रतीचीनं व्रजनन्दो हसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वै नश्चोदिदस्निगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुनमि प्रामतिभिरिहन्ति चित्रं देवानामुदगादनेकं चक्षुरमित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्ततु गच आन इडाभिर्वृदते सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदविवित्वै मनीखा जदत्यक्रच्चवृत्रहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वसे तरण विश्वतरसतो ज्योतिक्रदसे सूर्य विश्वमाभासिरोचनं तत्सूर्यस्य दैवतं तन्मयत्वं वर्ध्या कर्तो विवर्तगुं संजभार जदेदयुक्तहरितः सदस्तादात्री वासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं गृणुते द्यौरुपस्ते अनन्तमन्युनुदसहाजः कृष्णमन्यधरितः संभरन्ते बडमहा असि सूर्य बडादित्य महा असि महस्ते सतो महिमा पनश्यते धा देव महा असि सूर्य सर्वसा महा असि सत्रा देव महा असि महादेवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यमाश्रायन्त इव सूर्यं विश्वेन्द्रस्य भक्षता वसूनि जाते जजमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस निरगुंहसः पिबृता निरवद्याता तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेना देवो जातिभुवनानि वस्यन्